श्रीभाष्ये महासिद्धान्ते श्रुतिघटः श्रुतिघट्टे सदैव सोमिदं ग्रासीत् इति वाक्यस्य सविशेषपरत्वं तत्र निरूपितं स्वप्रकाशिकायां तद्विषयकं किञ्चित् विज्ञापनं करोमि। अद्वैतभिः श्रुतीनां वास्तविकतया प्रामाण्यं न अभ्युपगतं कथमिति चेत् ब्रह्मसत्यं जगन्मिथ्या इति वदद्भिः श्रुतिरपि ब्रह्मभिन्नत्वात् तस्याः अपि सत्यत्वं नास्ति, अतः श्रुतेः सत्यत्वं नास्ति चेत् श्रुतेरपि प्रामाण्यं नास्ति इत्यर्थे तत् पर्यवसितम्। तदेव स्वप्रकाशिकायाम् उच्यते वेदोनृतो नम सदसे अधुना दासेन सर्वाभेदाधिकारे विज्ञापनं क्रियते। तत्र आदौ अस्य अधिकरणस्य शास्त्रे संगतिः तावत् विचार्यते। अत्र अस्मिन् अधिकरणे विचारविषयः छान्दोग्य बृहदारण्यक कौशीतक्युपनिषत्सु श्रूयमाणः प्राणोपासन विशेषः। वेदवाक्य विचारपरत्वात् पूज्यार्थ विचारो भवन् अयम् विचारः मीमांसा शास्त्रे संगतो भवति। मीमांसा इति शब्दः स्वार्थे संप्रत्ययं प्राप्य विलसन् पूजितार्थ विचारे वृद्धप्रयोगेन निष्कृष्ट शक्तिः वरीवर्ति। तादृश विचार निबन्धात्मनि शास्त्रे अर्थात् ग्रंथे च अधिकृत्य कृते ग्रंथे इति सुभद्रामधिकृत्य कृतो ग्रंथस्सौ भद्रः। पुरुषोत्तमशब्दस्य यौगिकत्वं संभवति उत न इत्ययमर्थः इदानीं चिन्तापदम्। अत्र नारसिंहवपुश्रीमान् केशवः पुरुषोत्तमः इति सहस्रनामनि पठ्यते। तत्र शांकरं भाष्यं पुरुषाणाम् उत्तमः पुरुषोत्तमः इति ननु न निर्धारणे इति सूत्रेण निर्धारणषष्ठ्याः समासो न भवति इति प्रतिषेधात् कथं एवं विग्रहः इत्याशङ्क्य तत्र न निर्धारण इति सूत्रे जाति गुण क्रिया
अत्र सर्वान् आचार्यान् प्रणमामि दासेन कश्चन विषयः संक्षिप्ततया निरूप्यते छान्दोग्ये केचिदाहुः दिशतिः उततमादेशम् अप्राक्ष्यः इति भट्टारकाणां प्रसिद्धं श्लोकद्वयम् इदं श्लोकद्वयं तत्त्वसारस्थं सुदर्शनभट्टैः अनुगृहीतम् आचार्यपादैः तत्र आदेशशब्देन प्रशासिता अभिधीयते इति सिद्धान्तः व्यंजकत्वं परंतु सर्वेषु गो संस्थानेषु एकम् अनुगतं सामान्यं वर्तते तेन सामान्येन एतानि सर्वाणि अपि संस्थानानि संगृह्यन्ते तादृश सामान्यवत्वरूपेण सर्वेषां संस्थानानां व्यंजकत्वम् इति तर्हि अयं प्रश्नः उदेति तर्हि अश्वसामान्य अश्वसंस्थानस्यापि गोत्रव्यञ्जकत्वं भवतु इति प्रश्नः न उदेति तस्य अश्वसंस्थानस्य तादृशसामान्यवत्वाभावात् तत्र अश्वसंस्थाने उक्तं सामान्यं नास्ति अपरमिदं कल्प्यमानं सामान्यं नास्ति इति तर्हि तत्र आचार्यैः उच्यते एवं चेत् प्रथमं यत् सामान्यं कल्पितं गोसमवेतं यत् सामान्यं कल्पितं तत्तु अन्यथा सिद्धं भवति इति इत्युक्ते तत्र सामान्यद्वयं वर्तते प्रथमं गवि एकं सामान्यं गोत्वम् इति गोसमवेतम् एकं सामान्यं कल्पितं नमस्सभाये अद्य श्रीभाष्ये द्वितीयाध्याये तृतीयपादे प्रथमम् अधिकरणं वियत् अधिकरणम् इत्युच्यमानम् अधिकृत्य प्रस्तूयते अस्य अधिकरणस्य शास्त्रे द्विके अध्याये पादे च कथं संगतिः इति प्रथमं द्रष्टव्यं भवति तदर्थम् अत्र तृतीये पादे चतुर्थे पादे च किं प्रमेयम् इति ज्ञेयं भवति अत्र द्विके तावत् ब्रह्मणः कारणत्वमेव मुख्यप्रमेयतया स्थितं वर्तते अत्र द्वितीये अध्याये ब्रह्मणः कारणत्वम् अविरुद्धम् इति प्रतिपाद्यते
श्रीमते रामानुजाय नमः। आत्मतत्त्वविदां पुंसां यद्दास्यं लास्यारणं तद्वन्दे परमानन्दमिन्दिरामन्दिरं महः। शतदूषण्यां सप्तत्रिंशं जीवेश्वर ऐक्यभङ्गवादम् अधि तमपि वाक्यार्थम् अत्र विशदीचिकीर्षामि। शिष्टानां प्रमाणतमेषु श्रुत्यन्तेषु औपनिषदतत्त्वम् अधिकृत्य बहुप्रकाराः वाक्यविशेषाः श्रूयन्ते। काश्चन श्रुतयः भोक्ता भोग्यं प्रेरितारञ्च मत्वा ज्ञाज्ञौ द्वावजावीशनीशौ इत्यादयः स्पष्टं भेदं प्रतिपादयन्ति। अन्यास्तु काश्चन श्रुतयः सर्वं खल्विदं ब्रह्म तत्त्वमसि इत्यादयः तत्र अभेदं प्रतिपादयन्ति इति स्पष्टं दृश्यते। अत्र आसृत्युपक्रमाधिकरणं विज्ञाप्यते। फलाध्याये चतुर्थे द्वितीये उत्क्रान्तिपादे पञ्चममिदम् अधिकरणं समानाचासृत्युपक्रमात् अमृतत्वञ्चानुपोष्य तदापि ते संसारव्यपदेशात् सूक्ष्मं प्रमाणतश्च ततोपलब्धेः नोपमर्देनातः अस्यैव चोपपत्तेरूष्मा प्रतिषेधादिति चेत् न शारीरास्पष्टोक्ष्येकेषां स्मर्यते च इति सप्तसूत्राणि अस्मिन् अधिकरणे सन्ति। अस्मिन् अधिकरणे एव कण्ठतः सूत्रकारैः जीवन्मुक्तिवादः निरस्तः। एतदधिकरणोक्त जीवन्मुक्तिवादनिरसनम् उपजीव्यैव समन्वयाधिकरणे भगवता भाष्यकृता जीवन्मुक्तिवादः तत्र निरस्तः। आचार्येभ्यः अत्र सन्निहितेभ्यः महद्भ्यः च नमः। इदानीम् आरम्भणाधिकरणे कार्यकारणयोः अनन्यत्वविषये सौत्राः केचन अर्थाः प्रतिपाद्यन्ते। तत्र तदनन्यत्वम् आरम्भणशब्दादिभ्यः इति प्रथमसूत्रे तावत् श्रुतिगतेभ्यः वाचारम्भणं विकारो नामधेयं मृत्तिकेयतेव सत्यम् इत्यादिपदेभ्यः अथवा इत्यादिवाक्येभ्यः कार्यकारणयोः अनन्यत्वं प्रतीयते। तम् आधारीकृत्य अत्र ब्रह्मणः एवं ब्रह्मकार्यस्य च अभेदः तत्र समर्थितः। तदनन्तरं सूत्राणि सन्ति भावे च उपलब्धेः सत्त्वाच्च अपरस्य असद्व्यपदेशानेति चेन धर्मान्तरेण वाक्यशेषाद्युक्ते शब्दान्तराच्च पटवच्च यथा च प्राणादिः इति पञ्चसूत्राणि सन्ति। एतेषु सूत्रेषु कार्यकारणयोः अनन्यत्वं समर्थ्यते। तत्सूत्रगताः विषयाः इदानीं दासेन निवेद्यन्ते।
आचार्याय नमः परमयोगिने यः श्रुतिस्मृतिसूत्राणाम् अन्तर्ज्वरमसी समते अत्र सर्वेभ्यः विद्वद्वरेण्येभ्यः सर्वेभ्यः प्रणामान् वितीर्य सदसि अस्मिन् उपनयनस्य अध्ययनाङ्गत्वमेव न तु अध्यापनाङ्गत्वम् इत्ययं विषयः प्रस्तूयते। अयं च विषयः श्रुतप्रकाशिकायां तत्र अध्ययनविधिविचार अवसरे प्रस्तुतः। स्वाध्यायो अध्येतव्यः इति अध्ययनविधिवाक्ये तावत् अध्ययनस्य प्राथम्यं अध्ययनस्य प्राथम्यं वा तस्य उपनयन अङ्गकत्वं वा तत्र न प्रतीयते। परन्तु अष्टवर्षं ब्राह्मणम् उपनयीत तम् अध्यापयीत इति अध्यापनविधिरिति यद् पूर्वमीमांसकैः उच्यते तत्र तावत् उपनयनस्य अध्यापनाङ्गकत्वम् अध्ययनस्य अध्यापनविधिप्रयुतत्वम् उपनयनस्य च अध्यापनाङ्ग अध्यापनस्य च उपनयन अङ्गकत्वम् अथवा उपनयनस्य अध्यापनाङ्गत्वं च प्रतीयते इति शङ्का समर्थनी। शतदूषण्यां त्रयोदशवादः भेददूषणनिस्तारवादः इति तत्र सिद्धान्तस्य उपरि ये आक्षेपाः तेषां अत्र संक्षेपेण दासेन ये आक्षेपाः तदनन्तरं तस्य समाधानं च दासेन अत्र विज्ञाप्यते। अत्र पूर्ववादः अस्ति सन्मात्रग्राही प्रत्यक्षभङ्गवादः इति तत्र तु प्रत्यक्षं सन्मात्रग्राही इति मिथ्यावादिनां मतं तत्र खण्डनवेलायां सन्मात्रग्राहित्वं प्रत्यक्षस्य न भवति भेदस्यापि ग्रहणात् इत्युक्तं तत्र तेन आक्षेपः कृतः भेदग्रहणं नैव सम्भवति भेदस्य दुर्निरूपत्वात् इति इदानीं तस्य तेनैव अत्र आक्षेपः अस्मिन् वादे क्रियते यतो हि भेदस्य निरूपणं न शक्यम् इति अनन्तरं तत्र सिद्धान्तरीत्या समाधानम् अत्र